धीमहि कन्याकुमारी विद्महि तन्नो दुर्गिः प्रचोदयात्। सर्वमाङ्गलमाङ्गल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। हरि ओम। नारायणाय धीमहि वासुदेवाय विद्महे तन्नो विष्णुः प्रचोदयात्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कम् अनेकदन्तम् उपास्महे। गौरिगान्धारि देवतां पूजां करिष्ये। अक्षन्तैः पूजां करिष्ये, पुष्पैः पूजयामि, कलशां पूजां करिष्ये। सुन्नन्नोदः सहस्रारा ब्राह्मणं ब्राह्मणेभ्यो। अतल वितल सुतल रसातल अंगाविंग कलिंग गरुड गंधर्व कुंदल कुबेरा वायुदेवा वरुणदेवा तपोलोक मानवलोक मान्धोदरिलोक पूजां करिष्ये। ॐ राहु पूजाय नमः, ॐ केतु पूजाय नमः, ॐ शनि पूजाय नमः। नवग्रह पूजां करिष्ये, नवग्रह पूजां करिष्ये। तलातल तल तल रसातल अंगविंग कलिंग गरुड गंधर्व कुंदल कुबेरा वायुदेव वरुणदेव तपोलोक नागलोक नक्कलोक मांडवधरिलोक मानवलोक पूजां करिष्ये। ॐ तूर्पाय नमः, पडवराय नमः, उत्तराय नमः, दक्षिणाय नमः। ॐ चतुर्।